अथ षष्ठोऽध्यायः। श्रीभगवान् उवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रिय। यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न हि सन्न्याससङ्कल्पो योगी भवति कश्चन। आरुरुक्षो मुनिर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमकारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मसनुषज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मना बन्धुरात्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जिता अनात्मनस्तु शत्रुत्वे वर्तितात्मैव शत्रुवत्। जितात्मना प्रशान्तस्य परमात्मा समाहिता शीतोष्ण सुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कुटस्थो विजितेन्द्रिया युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः। सुरोन्मित्रारुदासीनः मध्यस्थो द्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततमात्मानं रहसि स्थिता एकाकी यतचित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मना नात्युच्छ्रितं नातिनीचं चैलाजी न कुशोत्तरं। तत्रैकाग्रमनः कृत्वा यतचित्तेन्द्रियक्रिया उपविशासने युज्यात् योगमात्मविशुद्धये। समं काय शिरोग्रीवं धारयन् अचलं स्थिरं सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थिता मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः। युज्यनैवं सदात्मानं योगी नियतमानसा शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नता न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुनः। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो नेङ्गते सोपमा श्रुता योगिनो यतचित्तस्य युज्यतो योगमात्मनः। यत्रो परमते चित्तं निरुद्धं योगसेवया तत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखम् आत्यन्तिकं यत्तद्बुद्धिर्ग्राह्यमितीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगाद् वियोगं योगसंज्ञितम्। स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। शनैर्शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किंचिद् अपि चिन्तयेत्। यतो यतो निश्चलति मनः चञ्चलमस्थिरं ततस्ततो नियमेतदात्मन्येव वशं नयेत्। प्रशान्तमनसंहेनं योगिनं सुखमुत्तममुपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। युज्यनैवं सदात्मानं योगी विगतकल्मषा सुखेन ब्रह्मसंस्पर्श आत्यन्तं सुखमश्नुते। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शना। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थिता सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र समं पश्यति यो अर्जुन। सुखं वा यदि वा दुःखं स योगी परमो मतः। योऽयं योगस्त्वया प्रोक्ता साम्येन मधुसूदन यतश्चाहं न पश्यामि चञ्चलत्वा स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करम्।
श्रीभगवान् उवाच असंशयं महाबाहो मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैरागेण च गृह्यते असंयतात्मना योगो दुष्प्रापिति मे मति वशात्मनो तु यतता शक्यो वाप्तुमपायतः। अर्जुन उवाच अयति श्रद्धयोपेतो योगच्छलितमानसः प्राप्य योगसंसिद्धिं कामगति कृष्ण गच्छति कच्छिन्नो भयविभ्रष्ट छिन्नाभ्रमेव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणापति एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषता त्वदन्य संशयशास्य छेत्ता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं ताद् गच्छति प्राप्य पुण्यकृतां लोकानुषित्वां शाश्वतीं समां शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमतां यतद्धि दुर्लभतरं लोके जन्मे यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूया संसिद्धो कुरु नन्दनं पूर्वाभ्यासेन तेनैव ह्रियते वशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाध्यत्तमानस्तु योगी संशुद्ध किल्मिषानेकजन्म संसिद्धिस्ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेरन्तरात्मना श्रद्धावान् भजते यो मां समयुक्ततमो मता। ओम तद्इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।